श्री संकष्टहर गणेशाष्टकम्। ओम अस्य श्री संकष्टहरण स्तोत्र मंत्रस्य श्री महागणपतिर्देवता संकष्टहरणार्थे जपे विनियोगः। ओंकार रूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजा सिन्दूरमूर्तिं। योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं। ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वासतेजश्चतुस्रं मध्ये होंकारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंशे अष्टौ शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै। राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करा सर्वलोका। पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम्। ओंकार रूपं हिमकर रुचिरं
त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्ये ओङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंशे अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम् ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुख
मभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वासतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसि अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम् ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं
कामधेन्वानिसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वासतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वांगषट्कं षडंसे अष्टो शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम् ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्
मत्तालिमालं ह्रीं ह्रीं ह्रीङ्कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये ओङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसि अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम् ओङ्काररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रीङ्कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं
मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठ ठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंशे अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम् ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो
बाह्यमभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंशे अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै। राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करा सर्वलोका। पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम्। ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिम्। योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं। ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै
पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वासतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै। राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करा सर्वलोका। पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति ह्यः संशयम्। ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं हुरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठ ठ ठ सहितै पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं
वाष्वतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वांगषट्कं षडंसे अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतबिलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम् ओंकाररूपं हिमकररुचिरं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणेनस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदबिल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीला शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्टः ठठ ठ सहितै पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्सूर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रं मध्ये ओंकारबीजं तदनु भगवतः स्वांगषट्कं षडंसे अष्टो शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता
वा ध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनाद्यै राजानस्तस्य भृत्या इव युवत्यकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करा सर्वलोका पुत्रा पुत्रः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति संशयम्।